भोः निबन्धानां सङ्ग्रहः अस्ति वा? अस्ति, तत्र पश्यतु। एतस्य अपेक्षया बृहत् पुस्तकं नास्ति वा? किमर्थम्? विश्वविद्यालये निबन्धस्पर्धा अस्ति, तदर्थम् अधिक विषयसङ्ग्रहः करणीयः अस्ति। तथा वा? आगच्छतु, ददामि। एतत् पुस्तकं पश्यतु, तस्य अपेक्षया उत्तमम् अस्ति। उत्तमम्? मम सख्याः समीपे एतत् पुस्तकं नास्ति, तस्य अपेक्षया अहम् अधिक विषयसङ्ग्रहं कर्तुं शक्नोमि। यदि सा अन्यत् पुस्तकं प्राप्नोति तर्हि भवत्याः अपेक्षया अधिकं विषयसङ्ग्रहं करोति। एवं वा? परन्तु अस्माकं ग्रन्थालयस्य अपेक्षया उत्तमः ग्रन्थालयः अन्यः नास्ति, अतः सा तत् प्राप्तुं न शक्नोति। भवतु, अहम् इदानीं गच्छामि। श्वः सर्वेषाम् अपेक्षया शीघ्रम् अत्र आगत्य सर्वं पठामि। अस्तु, तथैव करोतु।